ईशानस्तुतिः। व्यास उवाच प्रजापतीनां प्रथमं तेजसां पुरुषं प्रभुं भुवनं भूर्भुवं देवं सर्वलोकेश्वरं प्रभुम् ईशानं वरदं पार्थ दृष्टवानसि शङ्करं तं गच्छ शरणं देवं वरदं भुवनेश्वरं महादेवं महात्मानमीशानं जटिलं शिवं त्र्यक्षं महाभुजं रुद्रं शिखिनं चीरवाससं महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्रधानमधिकं जगत्प्रीतमधीश्वरं जगद्योनिं जगद्वीपं जैनं जगतो गतिं विश्वात्मानां विश्वसृजं विश्वमूर्तिं यशस्विनं विश्वेश्वरं विश्वनरं कर्मणामीश्वरं प्रभुं शम्भुं स्वयंभुं भूतेशं भूतभव्यभवोद्भवम् योगं योगेश्वरं सर्वं सर्वलोकेश्वरेश्वरं सर्वश्रेष्ठं जगच्छ्रेष्ठं वरिष्ठं परमेष्ठिनं लोकत्रयविधातारमेकं लोकत्रयाश्रयं सुदुर्जयं जगन्नाथं जन्ममृत्युजरातिगं ज्ञानात्मानं ज्ञानगम्यं ज्ञानश्रेष्ठं सुदुर्विदं दातारं चैव भक्तानां प्रसादविहितान् वरान् तस्य पारिषदा दिव्या रूपैर्नानाविधैर्विभोः वामना जटिला मुण्डा ह्रस्वग्रीवा महोदराः महाकाया महोत्साहा महाकर्णास्तथा परे अननैर्विकृतैः पादैः पार्थवेषैश्च वैकृतैः ईदृशैः स महादेवः पूज्यमानो महेश्वरः स शिवस्तात तेजस्वी प्रसादाद्यतिते ग्रतः तस्मिन् घोरे सदा पार्थ सङ्ग्रामे लोमहर्षणे द्रौणीकर्णकृपैर्गुप्तां महेश्वासैः प्रहारिभिः कस्तां सेनां सदा पार्थ मनसापि प्रदर्शयेत् ऋते देवान् महेश्वासाद् बहुरूपान् महेश्वरात् स्थातुमुत्सहते कश्चिन्न तस्मिन्नग्रतस्थिते न हि भूतं समं तेन त्रिषु लोकेषु विद्यते गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसज्ञा हतभूयिष्ठा वेपन्ति च पतन्ति च तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि ये चान्ये मानवा लोके ये च स्वर्गजितो नराः ये भक्ता वरदं देवं शिवं रुद्रमुमापतिम् इह लोके सुखं प्राप्य ये यान्ति परमां गतिं नमस्कुरुष्व कौन्तेय तस्मै शान्ताय वै सदा रुद्राय शितिकण्ठाय कनिष्ठाय सुवर्चसे कपर्दिने करालाय हर्यक्षवरदाय च याम्याया रक्तकेशाय सद्वृत्ते शङ्कराय च काम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे भास्कराय सुतीर्थाय देवदेवाय रंहसे बहुरूपाय शर्वाय प्रियाय प्रियवाससे उष्णीषिणे सुवक्त्राय सहस्राक्षाय मीडुषे गिरिशाय सुशान्ताय पतये चीरवाससे हिरण्यबाहवे राजन्नुग्राय पतये दिशां पर्जन्यपतये चैव भूतानां पतये नमः वृक्षाणां पतये चैव गवां च पतये तथा वृक्षैरावृतकायाय सेनान्ये मध्यमाय च श्रुवहस्ताय देवाय धन्विने भार्गवाय च
बहुरूपाय विश्वस्य पतये मुञ्जवाससे सहस्रशिरसे चैव सहस्रनयनाय च सहस्रबाहवे चैव सहस्रचरणाय च शरणं गच्छ कौन्तेय वरदं भुवनेश्वरम् उमापतिं विरूपाक्षं दक्षयज्ञनिबर्हणं प्रजानां पतिमव्यग्रं भूतानां पतिमव्ययं कपर्दिनं वृषावर्तं वृषनाभं वृषध्वजं वृषदर्पं वृषपतिं वृषशृङ्गं वृषर्षभं वृषाङ्कं वृषभोदारं वृषभं वृषभेक्षणं वृषायुधं वृषशरं वृषभूतं महेश्वरं महोदरं महाकायं द्विपिचर्मनिवासिनं लोकेशं वरदं मुण्डं ब्रह्मण्यं ब्राह्मणप्रियं त्रिशूलपाणिं वरदं खड्गचर्मधरं शुभं पिनाकिनं खण्डपर्शुं लोकानां पतिमीश्वरं प्रपद्ये देवमीशानं शरण्यं चीरवाससं नमस्तस्मै सुरेशाय यस्य वै श्रवणः सखा सुवाससे नमो नित्यं सुव्रताय सुधन्विने धनुर्धराय देवाय प्रियधन्वाय धन्विने धन्वन्तराय धनुषे धन्वाचार्याय ते नमः उग्रायुधाय देवाय नमः सुरवराय च नमोऽस्तु बहुरूपाय नमस्ते बहुधन्विने नमोऽस्तु स्थाणवे नित्यं नमस्तस्मै सुधन्विने नमोऽस्तु त्रिपुरघ्नाय भगघ्नाय च वै नमः वनस्पतीनां पतये नराणां पतये नमः मातॄणां पतये चैव गणानां पतये नमः गवां च पतये नित्यं यज्ञानां पतये नमः अपां च पतये नित्यं देवानां पतये नमः पूष्णोदन्तविनाशाय त्रक्षाय वरदाय च हराय नीलकण्ठाय स्वर्णकेशाय वै नमः इति श्रीमहाभारते द्रोणपर्वणि त्रधिकद्विशतोऽध्याये ईशानस्तुतिः।